नमस्कारः। अस्माकं योगनित्यजीवनम् इति वर्गे भवतां सर्वेषां स्वागतम्। अद्यतनविषयः अस्ति जीवने जामिता। जामिता इत्युक्ते बोर्डम् इन् लैफ्। वै वि आर् बोर्ड् वित् लैफ्। अस्मिन् लोके जनाः सर्वकार्येषु स्वस्वकार्येषु रताः सन्ति। तथापि कालान्तरे तेषु कार्येषु विरक्तताम् अथवा जामिताम् अनुभवन्ति. They experience boredom. They keep doing activities. After some time they experience boredom in that activity. यथा उदाहरणार्थं किञ्चित् तत्र विशिष्टभोजनम् अस्ति, तादृशभोजनं प्रति कश्चन आसक्तः अस्ति। यथा तत्र रसगुल्ला इति चिन्तयतु। परन्तु यदि सः पुरुषः प्रतिदिनं तदेव भुङ्क्ते तदानीं किं भवति? तस्मात् शीघ्रमेव जामिता आयाति। अन्यः पुरुषः कश्चन निद्रायां रतः अस्ति, तर्हि तस्य कृते निद्रा करणीया चेत् आनन्ददायकः विषयः अस्ति। परन्तु यदि सः एव पुरुषः दीर्घयात्रायां यदि शयानः अस्ति सः पुरुषः, तदानीं किञ्चित् कालानन्तरं सः जामिताम् अनुभवति। अथवा अन्यत् उदाहरणं, कश्चन पुरुषः स्वस्य गृहे सुखेन अस्ति, गृहं सम्यक् अस्ति, वातावरणं सम्यक् अस्ति, सः सुखेन वसति। किञ्चित् कालानन्तरं सः जामिताम् अनुभवति। सः चिन्तयति अहम् इदानीं दूरे पर्वतप्रदेशं गच्छामि, तदानीं सुखं लभ्यते इति। तर्हि पर्वतयात्रायां सः गच्छति। तर्हि किञ्चित् कालानन्तरं वनवासे स्थित्वा तर्हि पुनः जामिताम् अनुभवति, पुनः चिन्तयति अहं गृहं सुखम् इच्छामि, गृहं सुखम् एव सः पुरुषः कामयते। तर्हि इदानीं प्रश्नः अस्ति, किमर्थं जनाः जामिताम् अनुभवन्ति? सर्वाणि भौतिकसुखानि क्षणिकानि। मनुष्याः तु अनन्तेषणाम् इच्छन्ति। भौतिकसुखैः अनन्तेषणा न तृप्यति। अतः पुनः पुनः भौतिकसुखानां पुनरावृत्तिः यदा भवति तया तृप्तिः न भवति, किन्तु जामिता एव जायते। तर्हि यदा जीवने प्रतिदिनं तदेव पुनः पुनः अनुभवामः, तदानीं स्वाभाविकतया जामिता आयाति। जनाः परिवर्तनम् इच्छन्ति। सर्वदा the grass is greener elsewhere. भौतिकसुखस्य स्वरूपं किम् इति चेत् पुनरावृत्तिमयम् अपि च सीमितं च वर्तते। जनाः सामान्यतया अन्येषां सुखं दृष्ट्वा मोहिताः भवन्ति। अन्येषां सुखं दृष्ट्वा मम जीवनं दुःखमयम् अस्ति इति ते चिन्तयन्ति। तर्हि तदर्थं ते सर्वदा सुखस्य अन्वेषणाय प्रयत्नं कुर्वन्ति। यदा तादृशसुखं लभ्यते तर्हि तस्मिन् सुखे पुनः जामिता आयाति। एवम् अत्र चक्रं प्रचलति, सुखदुःखचक्रं प्रचलति। यथा काव्ये अथवा चलच्चित्रे केवलं हास्यं वा शोकः वर्तते, तदानीं रुचिकरं न भवति। तत्र मिश्रणमेव आवश्यकं, मिश्रणमेव रुचिकरं भवति। हास्यमपि भवेत्,
शोकः भवेत्, सर्वं मिश्रितं चेत् आनन्दम् अनुभवन्ति जनाः। एवम् एव जीवनम् अपि सुखदुःखमिश्रितं वर्तते। कश्चन पुरुषः विवाहितः चेत् जीवनं सुखमयं भवति इति चिन्तयति। अतः यदि कोऽपि पुरुषः विवाहितः चेत् तं पुरुषं दृष्ट्वा सः चिन्तयति, ओ सः पुरुषः सन्तुष्टः अस्ति, अहम् एकाकी अस्मि, अतः मम जीवनं दुःखमयम् इति चिन्तयति। तर्हि तत्र पुनः दुःखम् अस्ति। किञ्चित् कालानन्तरं सः पुरुषः विवाहितः भवति। तर्हि विवाहानन्तरं किञ्चित् कालानन्तरमेव सः अनुभवति यत् विवाहितजीवनं दुःखमयम् अस्ति इति। पूर्वं यत् सुखमासीत् इदानीं दुःखं जातम्। तर्हि अत्र सुखदुःखयोः पुनरावृत्तिः एव बन्धनं जनयति। तस्मात् तत्र विरक्तता अथवा जामिता पुनः जायते। तर्हि इदानीं जामिता तत्र सङ्केतः, समीचीनः सङ्केतः अस्ति जामिता। Why boredom is a positive sign? Boredom is not a negative sign. Boredom is a positive sign. विरक्तता अथवा जामिता साधनायाः महत्त्वपूर्णम् अङ्गम्। यदा जनाः भौतिकवस्तुषु तृप्तिं न प्राप्नुवन्ति तदा एव तेषां मनः आध्यात्मिकमार्गे प्रवर्तते। यदि जनाः केवलं गृहसुखे अथवा धनसुखे च तृप्ताः भवन्ति तर्हि ते पशुवत् जीवनं यापयन्ति। पशुषु अनन्तेषणा न वर्तते। अतः पशुषु जामिता न भवति। पशवः तु पुनः पुनः तदेव कुर्वन्ति, तथापि तेषु जामिता न वर्तते। मनुष्येषु अनन्तेषणा नित्यं वर्तते, अतः एव तेषु जामितायाः अनुभवः भवति। तर्हि जामितायाः तत्र उपायः कः? जामितानिवारणाय उपायः कः इति चेत् आध्यात्मिकता एव बन्धनस्य भङ्गाय आध्यात्मिकता एव शक्तिं ददाति। आध्यात्मिकता एव जनान् आनन्दं प्रति नयति। तर्हि आध्यात्मिकतायां जामिता भवति वा इति चेत् आध्यात्मिकतायां विरक्तता जामिता न सम्भवति, यतः पुनरावृत्तिः नास्ति। केवलं श्रद्धया साधनां करोति, भक्तिम् अनुभवति, भक्तिम् आचरयति, तर्हि जीवनं सन्तोषमयं भवति। तर्हि यदा जनाः योगनिष्ठजीवने प्रवेशं प्राप्नुवन्ति तदानीं तेषां पार्श्वे समयः नास्ति, यतोहि जीवने व्यस्तता भवति। यतोहि ते नित्यकर्माणि अनन्तरं जगतः सेवा एतत् सर्वं कुर्वन्ति खलु। अतः जीवनम् आनन्दमयमेव भवति, अतः जामितायाः अवसरः नास्ति। तर्हि अन्ततो गत्वा अत्र किम् अवगन्तुं शक्नुमः इति चेत् भौतिकसुखानि क्षणिकानि, मनुष्याणां वास्तविकं लक्ष्यम् अनन्तेषणा, किन्तु ते भौतिकसुखेषु अनन्तेषणायाः अन्वेषणं कुर्वन्ति इति कृत्वा पुनः पुनः जामितां प्राप्नुवन्ति। तर्हि वस्तुतः जामिता
शुभा वा अशुभा वा इति चेत् शुभा एव, यतः सा जामिता भौतिकसुखस्य व्यर्थतां बोधयति। सुखदुःखचक्रात् मोक्षः केवलम् आध्यात्मिकमार्गेण लभ्यते। तदर्थं किम् आवश्यकम् इति चेत् भक्तिः आवश्यकी अस्ति। पूर्वमपि मया एकवारं चर्चितम् आसीत् यत् यदा किमपि प्रष्टव्यं परमात्मानं दृष्ट्वा किमपि प्रष्टव्यं मह्यम् एतत् ददातु इति, तत् किम् इति चेत् लौकिकवस्तु नास्ति, परन्तु भक्तिः एव प्रष्टव्या। यदा भक्तिः लभ्यते तदानीं सर्वं लभ्यते, तदानीं साधना रसकरं रुचिकरं भवति। साधनायां रसः नास्ति चेत् व्यर्थमेव साधना। भक्तिं विना साधनायां रसः न भवति। अतः किमपि प्रष्टव्यं चेत् केवलं भक्तिः एव प्रष्टव्या इति अत्र अद्यतनविषयः अस्ति। किमपि वक्तव्यं वा? नो चेत् अग्रे गच्छामः। अस्माकं करपत्रं प्रति गच्छामः। भगिनी, यामिता वा जामिता किमस्ति? जामिता मीन्स् बोर्डम्। जकार जामिता इति वयं वक्तुं शक्नुमः, विरक्तता इति वक्तुं शक्नुमः। इत्युक्ते वस्तुतः संस्कृतभाषायां साक्षात् किं तत्र बोर्डम् इत्यस्य साक्षात् अनुवादः नास्ति। इत्युक्ते उद्वेगः इति वयं वदामः, रेस्ट्लेस्नेस् इति वयं वदामः। we do an activity and then we get restless with that activity इति उद्वेगः इति वक्तुं शक्नुमः, अथवा अरुचिकरम् इति वक्तुं शक्नुमः, lack of interest इति वक्तुं शक्नुमः, उदासीनता इण्डिफरेन्स् इति वक्तुं शक्नुमः, अथवा क्लान्ति। बहवः जनाः सन्ति ये आध्यात्मिक मार्गे गच्छन्ति किन्तु तत्र आनन्दं न प्राप्नुवन्ति। पूर्णतया तेषां मनः न गच्छति तत्र, ते न प्राप्नुवन्ति। न इत्युक्ते तत्र वास्तविकमार्गः अस्ति वा न वा इति अपि चिन्तनीयं। तत्र आध्यात्मिकमार्गः इत्युक्ते लोके बहवः जनाः वदन्ति आध्यात्मिकमार्गे किमपि करोति इत्युक्ते केवलं किमपि पठन्ति तत्र रुचिः नास्ति इति न। केवलं मन्दिरं गच्छन्ति, तत्र सत्सङ्गे प्रवचनं शृण्वन्ति, किन्तु जीवने तस्य आचरणं न कुर्वन्ति। किन्तु इति प्राथमिक इति आरम्भं भवति न, आरम्भः। आमामाम्, इत्युक्ते श्रवणम् आवश्यकं। वदतु। गत्वा वा केनापि महात्मा तेषां वचनं श्रुत्वा एव मनसि ध्यायते न मम जीवनस्य लक्ष्यं किम् अस्ति वा किमपि यदि ते पठन्ति, किन्तु इति सर्वे इति न भगिनी इत्युक्ते वयं बहु किमपि शृण्मः खलु, वयं कुत्रचित् गच्छामः, शृण्मः, बहु सम्यक् अस्ति, मम बहु रुचिकरम् अस्ति इति शृण्मः, आनन्दम् अनुभवामः, अपि च गृहं प्रति गच्छामः। तावदेव। गृहे गत्वा तस्य आनयनं कथम् इति न जानीमः, व्यवहारे आनयनं कथम् इति न जानीमः। अस्माकम् एकघण्टायां यद् वयं शृण्मः तेन वयम् अवगन्तुं न शक्नुमः अस्माकं जीवने तस्य आनयनं कथम् इति। तर्हि अत्र योगनिष्ठजीवने कः भेदः इति चेत् अत्र यद् वयं यस्य अध्ययनं कुर्मः तस्य जीवने आनयनम् इति अपि वयम् अवगच्छामः,
तस्य आनयनं वयं कुर्मः ततः एव वयं वदामः सर्वदा यत् 99% प्राक्टिस् योगा 1% इस् नालेज् आम् अस्तु तर्हि यद् किमपि वयं वदामः तस्य जीवने आनयनार्थं तत्र मार्गाः सन्ति तादृशमार्गाणां वयम् अभ्यासं कुर्मः तर्हि इदानीं ब्रह्मचर्यभावः इति वयं वदामः तस्य अभ्यासं कुर्मः प्रतिदिनं कुर्मः इदानीं मरणकाले परमात्मनः स्मरणं भवति वा इदानीं तत्र प्रतिदिनं वयं लौकिकवस्तुषु व्यवहारं कुर्मः तस्मिन्नेव रताः स्मः चेत् तर्हि अन्तिमकाले परमात्मनः स्मरणं भवति वा कदापि न भवति तर्हि तत्र तदापि ओ मम पुत्रः किं करोति मम गृहस्य किं भवति तस्य एव चिन्तनं भवति तर्हि प्रतिदिनं ब्रह्मचर्यभावः यदा भावस्य ग्रहणं न कुर्मः तदानीं अन्तिमदिने यदा मरणम् आयाति तदानीं परमात्मनः चिन्तनं तदानीमपि भवति यतोहि प्रतिदिनं ब्रह्मचर्यभावस्य अभ्यासं कुर्मः तर्हि ब्रह्मचर्यभावस्य अभ्यासः कथं करणीयम् इति पद्धतिः अस्ति साधनायां तस्य अध्ययनं तस्यापि ज्ञानं लभ्यते तर्हि साधनायाम् एकः एव पाठः इति नास्ति बहवः पाठाः सन्ति तत्र मार्गाः सन्ति येन तत्र प्रतिदिनं वयम् अभ्यासं कुर्मः प्रतिक्षणम् अभ्यासं कुर्मः तेन किं भवति इति चेत् मनः पक्वं भवति चेत् तदानीं तत्र अभ्यासः भवति सर्वम् अभ्यासेन एव भवति खलु इदानीं भवती पूर्वम् उपवासः निर्जल उपवासः न कृतवती एव उपवासमेव न कृतवती भिन्नरीत्या कृतवती परन्तु इदानीं यदा उपवासं कर्तुम् आरब्धवती तर्हि किञ्चित् कालानन्तरम् अभ्यासः जातः तदनन्तरं यदि न करोति तदानीं तत्र यू फील् गिल्टी ओ मया न कृतम् इति खलु इति तत्र यत्किमपि वयं शृण्मः तस्य जीवने आनयनं कथम् इति बहु मुख्यविषयः अस्ति तस्य एव अत्र अस्मिन् मार्गे सम्यक्तया अस्माकम् उपदेशः लभ्यते अन्यत्र यत्किमपि शृण्मः तस्य आनयनं कथम् इति न जानीमः अन्यत्र बहु किमपि शृण्मः सर्वं सम्यक् इति नास्ति बहुत्र सम्यक् अपि भवितुम् अर्हति परन्तु तस्य जीवने आनयनं कथम् इति न जानीमः परन्तु योगनिष्ठजीवने कथम् आनयनम् इति वयं जानीमः यदा वयं जानीमः तदानीं मनः उपरि अधोभागे न गच्छति सर्वदा काम एव भवति अतः जामिता न आयाति आध्यात्मिकजीवने जामिता न आयाति अस्तु प्रारम्भिकस्तरे यतोहि एतावता स्थिरता न लब्धा खलु तदानीं जामिता अस्ति इति भाति अस्माकं यतोहि यदा कोऽपि पुरुषः यतमानस्तरे अस्ति इदानीमेव योगनिष्ठजीवने प्रवेशं सः पुरुषः प्राप्तवान् तदानीं सः सर्वस्य सम्यक्तया जीवने एतावता अभ्यासं न कृतवान् तस्य आनयनं न कृतवान् तदानीं सः प्रायः जामिताम् अनुभवितुं शक्नोति परन्तु यदा सः पुनः पुनः कृत्वा स्थिरतां प्राप्तवान् तदानीम् अवश्यमेव जामिता न भवति यतोहि मनः तस्यां दिशि गच्छति यदा तस्यां दिशि मनः लग्नमस्ति तदानीम् अन्यत्र गमनार्थं मनसः अभ्यासः नास्ति इदानीम् इत्युक्ते अभ्यासेन कौन्तेयः इति वदति खलु कृष्णः तदेव अत्रापि अस्ति अभ्यासेन कौन्तेयः दीर्घकालनिरन्तरम् अभ्यासः करणीयः सत्यं तदा कुर्मः चेत् तदानीं जामिता नास्ति किमपि नास्ति रुचिकरम् आनन्ददायकं जीवनं किमपि तत्र यतोहि अस्माकं पृथक् अस्तित्वमेव नास्ति खलु यदा साधनां वयं कुर्मः साधनायाः पद्धति सुचित्रा भगिनी जानाति साधनायाः पद्धतिं वयं जानीमः चेत् तदानीम् अस्माकं पृथक् अस्तित्वमेव नास्ति पृथक् अस्तित्वम् अस्ति चेदेव जामिता एतत् सर्वम् अस्ति खलु पृथक् अस्तित्वमेव नास्ति ब्रह्मचर्यभावः अस्ति सर्वदा तदानीं किमर्थं जामिता एकाकी अस्ति चेदपि जामिता नास्ति
अस्तु। किमस्ति सुचित्रा भगिनी, किमपि वदति वा भवती? न श्रूयते भगिनि। जामिता अस्ति वा न वा? भवती किं चिन्तयति? न श्रूयते भगिनि। किमपि न श्रूयते। श्रूयते वा? पुनः इदानीं श्रूयते, वदतु। तत्र जामितभावः इति नास्ति, केवलं तु एक भिन्नरीत्या एक अनुभवः अस्ति। तद् जामिता इति वक्तुं न शक्नुमः, आनन्दस्य अनुभूतिः अस्ति। इदानीं तु एकाकी भावः इति नास्ति, सर्वदा एकः किमस्ति, परमपुरुषस्य सान्निध्यम् एव अस्ति इति चिन्तयामि, न जानामि, परन्तु जामितभावः नास्ति वा एकाकी भावः नास्ति। तत् सम्यक् भगिनि, समीचीनम्, उत्तमम्। इति एव अस्ति, इति एव मम अनुभवः अपि अस्ति। यतोहि तत्र परमपुरुषः सर्वदा अस्ति इति भावः अस्ति खलु, तर्हि जामिता नास्ति, किमपि नास्ति इत्युक्ते अग्रे किं मया किं करणीयं तत्र एव मम सेवाकार्यं किम् अस्ति तत्र मम मनः गच्छति, तावदेव। इति अपि मम अनुभवः अपि अस्ति। अस्तु, अहं वदामि किम् आर्य? वदतु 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 स्वामीजि, भवतः अनुभवः कः? अवश्यं जामिता भविष्यति आध्यात्मिकप्रयाणे अपि। साधारणतया तदेव दृश्यते, किन्तु यदि 10 वर्षानन्तरं जामिता न भवति तर्हि 15 वर्षानन्तरं जामिता भवति, नास्ति चेत् 30 वर्षानन्तरमपि जामिता अवश्यं भवति। किन्तु यदि सः साधकः अनन्यभक्तिः अस्ति, पूर्वं भवता उक्तम्, अनन्यभक्तिः अस्ति, साधना अपि तथैव करोति चेत्, इत्युक्ते सरलरूपेण साधने सः अस्ति, सा अस्ति, तर्हि जामिता न भवति, नास्ति चेत् अवश्यं भवति कालानन्तरं। सत्यं सत्यम्, इत्युक्ते सम्यक् सम्यक् इति एव अस्ति तत्र। इत्युक्ते अस्माकम् आसक्तिः साधनायाम्, अस्मासु भक्तिः कियती अस्ति, एतत् सर्वम् आधारीकृत्य एव जामिता अस्ति वा न वा। इत्युक्ते वास्तविक आध्यात्मिकता वा केवलम् उपरि उपरि आध्यात्मिकता वा इति अपि अवश्यमस्ति। आध्यात्मिकतायाम् अहं प्रविष्टा अस्मि, परन्तु तत्र कस्मिन् स्तरे अस्मि अहम् इदानीं? यतमानस्तरे एव 10 वर्षपर्यन्तम् अपि अहं यतमानस्तरे एव अस्मि इति चिन्तयतु। सर्वं सम्यक् न करोमि, अद्य करोमि, श्वः न करोमि, पुनः किञ्चित् करोमि, किञ्चित् न करोमि इति एवं अहं करोमि चेत् तत्र जामिता भवति एव। परन्तु यः निरन्तरप्रयासः, अभ्यासः दीर्घकालपर्यन्तं करोति, तर्हि किञ्चित् कालानन्तरं स्वभावः, अवश्यं स्वभावः भवति, भक्तिभावः वर्धते, तदानीं जामिता न भवति इति। आम् स्वामीजी, तथैव अस्ति। ओके, तर्हि सम्यक् अस्ति चर्चा। तर्हि अस्माकं करपत्रं प्रति गच्छामः वा? ओके, अस्मिन् जगति मनुष्याः कथं जीवेयुः इति अत्र अस्माकं विषयः अस्ति। अस्माभिः उक्तं यत् सृष्टिचक्रे यदा मनुष्याणाम् आविर्भावः भवति तदानीं मनुष्येषु चैतन्यस्य प्रतिबिम्बः सम्पूर्णतया भवति इति अस्माभिः दृष्टं। दशवादने मनुष्येषु प्रकृतेः प्रभावः न्यूनः अस्ति पशूनाम् अपेक्षया, तथापि मनुष्याः प्रकृतेः प्रभावात् सम्पूर्णतया विमुक्ताः न सन्ति। इतोपि तेषाम् अग्रगमनम् आवश्यकम् अस्ति, 12 वादनपर्यन्तं गमनार्थं।
तर्हि तत्र किं किं भवति इति चेत् मनुष्याः प्रकृतेः नियमानां पालनं न कुर्वन्ति चेत् तदानीं तेषाम् अधोगमनं भवति, कर्मफलानां सञ्चयः भवति, सङ्ग्रहः भवति। तर्हि पुनः जन्ममरणचक्रे ते पतन्ति। अपि च तादृशाः साधनामपि न कुर्वन्ति, यतोहि तेन किं भवति इति चेत् चैतन्यस्य विस्तारः अपि न भवति। परन्तु शीघ्रतया अग्रगतिः भवेत्, स्थूलात् सूक्ष्मपर्यन्तम् अग्रगतिः भवेत् चेत् तदानीं प्रकृतेः नियमानां पालनम् आवश्यकम्, अनन्तरं साधना अपि आवश्यकी। तर्हि अत्र एतादृशकर्माणि उत्तमकर्माणि इति वयं वदामः। प्रकृतेः नियमानां पालनम् अपि च साधना, एतादृशकर्माणि उत्तमकर्माणि। तेन किं भवति इति चेत् तत्र उत्तमकर्माणि विद्यामाया इति वयं वदामः वस्तुतः। तर्हि उत्तमकर्माणि इत्युक्ते विद्यामाया, तत्र वैराग्यं विवेकः इति अंशद्वयं। वैराग्यम् इत्युक्ते विरागस्य भावः। जगति वयं वसामः, परन्तु जगति यानि स्थूलवस्तूनि सन्ति तेभ्यः वयं रताः न भवामः। भगिनी, मम एकः प्रश्नः अस्ति, यदि विराग इति वदामः विशिष्टराग इति न वक्तुं शक्नुमः वा? राग मीन्स् आसक्ति भवति, विशिष्ट आसक्ति न, अत्र विराग इत्युक्ते विगतः रागाः। विगतरागः, अस्तु, ओके, अहं वि इति विशिष्ट अपि वक्तुं शक्नोमि, तदा विशिष्ट इति प्रयोगः अपि भवति वि इत्यस्य। आमां, परन्तु अत्र विगतः रागः अस्ति, अस्तु इति अहं चिन्तितवती, इति कथं भवति। धन्यवादः। आमामां। तर्हि अत्र वैराग्यम् इति दृष्टवन्तः। तर्हि अनन्तरम् अत्र अस्ति विवेकः। विवेकः इत्युक्ते उचितः कः अनुचितः इति यद् वयं भेदं स्थापयितुं शक्नुमः, तदेव तत्र विवेकः इति वयं वदामः। यथा तत्र मधुपानम् अस्ति, मधुपानस्य सामान्यतया प्रयोगः हानिकारकं वर्तते, परन्तु तस्य प्रयोगः औषधेषु उचितप्रयोगः अस्ति। एतादृशज्ञानमेव विवेकः इति वयं वदामः। तर्हि उत्तमकर्माणि कानि येन अस्माकम् अग्रगतिः भवति इति चेत् विवेकः वैराग्यम् इति विद्यामायायाः अंशः। विद्यामायायाः सहायं स्वीकुर्मः चेत् अग्रगतिः भवति, अविद्यामायायाः सहायं स्वीकुर्मः चेत् अधोगतिः भवति। तत्र स्थूलपर्यन्तम् अस्माकं गमनं भवति। तर्हि अत्र विद्यामाया अविद्यामाया परस्पर विरुद्धशक्तिद्वयं प्रकृतेः। तर्हि अत्र अविद्यामायायाः या अनुचितकर्माणि सन्ति, येन अस्माकम् अधोगतिः भवति, तर्हि तदानीं मनः स्थूलवस्तूनि आसक्तः, यदा स्थूलवस्तूनि आसक्तिं प्राप्नुवन्ति तदानीं प्रकृतेः प्रभावः अधिकः भवति। यदा प्रकृतेः प्रभावः अधिकः भवति तदानीम् अग्रगतिः पुरुषोत्तमं प्रति अस्माकम् अग्रगतिः स्थगिता भवति। तर्हि अस्माकं कार्याणि प्रकृतिनियमानुगुणम् अस्ति वा न वा इति अस्माभिः चिन्तनीयं। प्रकृतिनियमानुगुणं नास्ति चेत् तत्र अग्रगतिः स्थगिता भवति इति तावत् पर्यन्तम् अस्माभिः दृष्टं। तर्हि अनुचितकर्माणि, दुष्टकर्माणि कानि, अविद्यामायायाः अंशाः के इति इदानीम् अग्रे द्रष्टव्यं। तदर्थम् अत्र अहम् इदानीं स्क्रीन् शेर् करोमि।
दृश्यते वा मम स्क्रीन्? दृश्यते इदानीम्। ओके, सुचित्रा भगिनी पठितुमिच्छति वा? न श्रूयते भगिनी? सुचित्रा भगिनी? श्रूयते वा? ओके, अधुना एव श्रूयते। परन्तु किमपि अन्तर्जालस्य समस्या अस्ति इति चिन्तयामि। स्क्रीन् मध्ये अहं किमपि न पश्यामि। ओ एवं वा? पुनः लागिन् करिष्यामि। ओके, तर्हि सरला भगिनी पठति वा? यानि कर्माणि स्थूलवस्तुषु मनः आकर्षयन्ति अपि च प्रकृतिनियमविरुद्धं कार्यं कर्तुं प्रेरयन्ति तानि दुष्टकर्माणि अथवा अविद्यामाया भवन्ति। अविद्यामाया शरणां रिपूणां षट्शत्रवः अष्टापाशानाम् अष्टौ बन्धनानि च कर्त्री भवति। कामः, पार्थिवविषया अभिलाषः, क्रोध, रोषः, लोभः, वित्तेहा, मोह, आकर्षणं, मदः, अलीकता, मात्सर्य, ईर्ष्या च षट्शत्रवः सन्ति। भयं, भीः, लज्जा, ह्रीः, घृणा, द्वेषः, शङ्का, सन्देहः, कुलः, उच्चवंशः, शीला, संस्कृते जटिलता, मानम्, अलीकता, जुगुप्सा, पिशूनता च अष्टौ बन्धनानि सन्ति। षट् इत्यस्य षड्, रिपुः इत्यस्य च शत्रवः इति अर्थः। एते षट् शक्तयः मनुष्येषु शत्रवः इति उच्यन्ते यतः ते मनः स्थूलतायाम् उपसंहरन्ते, सूक्ष्मं प्रति गमनं च निवारयन्ति। जीवात्मनः परमपदं सूक्ष्मम् अस्ति। यत्किमपि च परमपदं प्राप्तुं जीवात्मनं निवारयति तत् तस्य शत्रुः। एते षट् शक्तयः अतः षट् शत्रवः इति उच्यन्ते। अष्टापाशा इत्यस्य अष्टौ बन्धनानि इति अर्थः। पाशे हि कश्चित् बद्धः चेत् स्वस्य वा स्वस्याः अष्टपाशाः, अष्टपाशाः, अष्टान अष्टपाशाः, मुद्रणदोषः अस्ति। अष्टपाशाः इत्यस्य अष्टौ बन्धनानि इति अर्थः। पाशे हि कश्चित् बद्धः चेत् सः स्वस्य वा स्वस्याः गतिसामर्थ्यस्य नाशं करोति। मनुष्याणां गतिः स्थूलात् सूक्ष्मपर्यन्तं भवति इति वयं सृष्टौ पश्यामः। अर्थात् मनुष्यैः सूक्ष्मं प्रति गन्तव्यं सूक्ष्मं प्रति गन्तव्यं भवति, परन्तु अष्टपाशेषु यथा लज्जा, भयं, घृणम् इत्यादिषु प्रतिसरणेन मनुष्याः स्थूलेषु एव लीनाः भवन्ति। सूक्ष्मं प्रति तेषां प्रगतिः निवृत्ता भवति। इदानीं दत्तमस्ति अविद्यामाया का अस्ति, तेषां षडरिपवः अष्टपाशा सन्ति, ते मिलित्वा इति अविद्यामाया वदामः। अनेन किं भवति, अस्माकं प्रगति स्थूलतात् सूक्ष्मं प्रति न भवति, बाधा आगच्छति सूक्ष्मं प्रति प्रगति कृते, किन्तु यत् पूर्वं स्थितिः अस्ति तस्य अधो गच्छति यदि एते दोषाः आगच्छन्ति अस्माकं व्यवहारे।
तो इति कानि के दोषाः सन्ति षट्रिपवः अस्ति काम इति अस्माभिः इच्छा इति पार्थिव वस्तूनि प्रति लोके विषयाः सन्ति अस्माकं ये इन्द्रियाणि सन्ति तेषां ये विषयाः सन्ति तेषां प्रति यत् अस्माकं आसक्तिः भवति तत् भवति काम यदि कामस्य पूर्तिः न भवति तत्र क्रोधम् आगच्छति तो क्रोधः आगच्छति तो इति पुनः अधिकं काम जायते तत्र अपि यदि कामस्फूर्तिः भवति तदा लोभः जायते अधिकं मया इति प्राप्य भवेत् इति भवति तदनन्तरं यदि वस्तूनि वयं प्राप्नुमः तदनन्तरं मोहः अपि जायते यथा किमपि मम पुत्रः किमपि करोति अहं तस्य दोषः अपि अस्ति तो अहं माता एव तत् दोषं न पश्यामि किन्तु पुत्रस्य मोहः कृते अहं तत् I let go that so मम पुत्र अपि तस्य पन्थं भवति तस् न तस्य दोषाः तस्य सम्यक् न कर्तुं शक्नोमि इति भवति माता यदि पुत्रस्य पुत्रमोह मायाम् इति आगच्छति इति उदाहरणं भवति तथा मद भवति ईर्ष्या भवति मद इति अहं किमपि मद अस्ति प्रैड् इति भवति मम कृते किमपि अस्ति तस्य अहम् अहङ्कारं करोमि इति भवति मद आश्चर्य ईर्ष्या इति आगच्छति तो एते सर्व शत्रवः सन्ति यदि तेषाम् वयं सूक्ष्मतया इंटॉक्सिकेशन खलु मदः intoxicated with something तेषां सूक्ष्मतया न निवारणं कुर्मः तत्र वयम् अधोगति प्रति गच्छामः इति भवति अष्टपाशा अस्ति लज्जा घृणा शङ्का किमपि संशय भवति इति मम कुल उच्च अस्ति अन्यत् प्रति ये तेषाम् इति वंशस्य अहङ्कार भवति इति जुगुप्सा अस्ति कोऽपि अन्य करोति तस्य प्रति जुगुप्सा कथं वदामः भगिनि जुगुप्सा जानामि इदानीं वक्तुं शक्नोमि जुगुप्सा इस् लैक् backbiting Jugupsa, I think, is backbiting. Disgusting. अस्तु तो एते सर्वे दोषाः अस्माभिः निष्कासनीयाः इति अस्ति अत्र अस्मिन् वेदे अविद्यामायाका षड् रिपवः अष्टपाशाः ते मनुष्यं बन्धनं कुर्वन्ति मनुष्ये एते बध्नाति एतानि बध्नन्ति ओके
समीचीनम्। अस्य विषये अस्माभिः पूर्वमपि चर्चितम्। अस्माकं तु 1000 वृत्तयः सन्ति, तेषु एका एव वृत्तिः परमपुरुषं प्रति अस्ति। आकर्षणं परमपुरुषं प्रति एका एव वृत्तिः अस्ति। अन्याः सर्वाः वृत्तयः अन्यासु दिशि एव गच्छन्ति। तर्हि तत्र तादृश एका वृत्ति परमपुरुषं प्रति या वृत्तिः अस्ति, सा वृत्तिः जागरिता चेत् तदानीं तत्र एते सर्वे अष्टपाशाः षड्रिपवः तेषाम् अस्तित्वं न भवति। तर्हि तत्र भक्तिभाव इत्युक्ते भक्तिभावः भवेत्, परमात्मनं प्रति आकर्षणं भवेत्, तदानीम् एतादृशभावनाः न्यूनाः भवन्ति, ते स्वयमेव अपगच्छन्ति। तर्हि एतादृश भावनानाम् अधीने भवति कश्चन, यदा तस्मिन् भक्तिभावः नास्ति तर्हि स्थूलवस्तूनि सह आकृष्टः अस्ति, तदानीं तादृश अहङ्कारः स्वस्मिन् सः तिष्ठति, अहङ्कारे तिष्ठति, तदानीम् भावनाः भवन्ति। तदर्थमेव वयं वदामः जगतः हितः इति किमर्थं वयं वदामः इति चेत्, यदा जगतः सेवां कुर्मः तदा मनः वर्धते। यदा मनः वर्धते तदानीं मनसि एतादृशभावनाः स्वयमेव अपगच्छन्ति, शनैः प्रयासेन अपगच्छन्ति। तदर्थं सेवा बहु आवश्यकी अस्ति। यतोहि तत्र भावना तत्र किम्, अत्र यः पुरुषः मम पुरतः अस्ति, यस्य कृते अहं परमात्मनः यन्त्ररूपेण सेवां करोमि, यः मम पुरतः अस्ति सः अपि ब्रह्म अस्ति, तस्य कृते सेवां करोमि इति यादृशभावनया वयं सेवां कुर्मः, तेन किं भवति इति चेत् मनसः शुद्धीकरणमेव भवति। द स्माल् मैण्डेड् थिङ्किङ्ग् विल् एक्चुलि गो अवे, रैट्। स्वस्य पृथक् अस्तित्वम् एव अपगच्छति इति अस्ति अत्र। ओके, ओके। सुचित्रा भगिनी अग्रे पठितुमिच्छति वा? भगिनी अस्ति वा? इदानीमपि न श्रूयते भगिनि, प्रायः नेट्वर्क् समस्या अस्ति भवत्याः। अस्तु, किं स्वामीजी पठितुम् इच्छति वा? आचार्य अवश्यम्। ओके, पठतु। कस्मात् विद्यामायायाः विद्यामायायाः अनुसरणं सत्कर्म स्यात्, अपि तु अविद्यामायायाः अनुसरणं दुष्टकर्म स्यात्, दुष्कर्म। विद्यामाया क्रमेण सूक्ष्मं प्रति कश्चित् नयति, अविद्यामाया च सूक्ष्मं प्रति प्रगतिम् अवरुध्यति। सृष्टिनियमानुसारं मानवस्य गतिः सूक्ष्मं प्रति भवति। सर्वैः च विद्यामायायाः अनुसरणं कर्तव्यं भवति। अनेन तेषां सूक्ष्मं प्रति गतिः त्वरिता भवति। कश्चन शीघ्रं परमपङ्क्तौ पुनः आगच्छति। अस्तु, यदि विद्यामायायाः विद्यामाया मार्गेण कोऽपि गच्छति तर्हि तस्य कर्म सत्कर्मरूपेण भविष्यति। अपि च यस्य अविद्यामायामार्गेण क्रियाचर्या भवति, ते दुष्कर्मरूपेण भवति। अनन्तरं
इत्युक्ते प्रथमं तु तथैव न दृश्यते। अविद्यामायायाः यदि अहं कुटुम्बे आसक्तिरूपेण अस्मि तर्हि प्रथमं न दृश्यते एतत् दुष्कर्म इति। दुष्कर्म इत्युक्ते दुष्टकर्म इति नास्ति, तस्य फलं अनन्तरं दास्यन्ति खलु, सूक्ष्मं प्रति प्रगतिम् अवरुध्यति इति। न, विद्यामाया इत्युक्ते भवान् किं चिन्तयति अत्र? यद् पूर्वं चर्चितं खलु, अत्र विवेकः वैराग्यम्। विद्यामाया इत्युक्ते विवेकः वैराग्यं, प्रकृतेः नियमानां पालनं, तदनुगुणं वयं गच्छामः चेत् तदेव सत्कर्म। सत्कर्मेण अग्रगतिः भवति, सूक्ष्मं प्रति गमनं भवति। अविद्यामाया इत्युक्ते यद् इदानीमेव चर्चितम्, 8 रिपवः 6 पाशाः। पशुजीवने व्यस्ताः भवामः चेत् तत्र एते रिपवः आगच्छन्ति, एते रिपवः तिष्ठन्ति, अपि च पूर्वजन्मनि संस्काराः सन्ति चेत् तेनापि एते रिपवः भवन्ति। मनसः शुद्धीकरणं न जातम् एतावता। तर्हि अविद्यामायाः पालनेन अग्रगतिः स्थगिता भवति, अग्रगतिः न भवति। तर्हि तत्र पुनः जन्ममरणचक्रे ते पतन्ति, संस्काराः भवन्ति, कर्मफलस्य भोगः पुनः भवति, कर्मफलस्य भोगार्थं पुनः जन्म भवति। आम्, किन्तु अविद्यामाया मार्गे प्रथमं तथैव न दृश्यते खलु। तथैव न दृश्यते। मम कर्तव्यमस्ति एतत् करणीयम् इति चिन्तयन्ति। किं करणीयं? कार्यालये कार्यं करणीयं, कार्यालये कार्यं करणीयं, तद् अविद्यामाया इति न। अविद्यामाया इति पूर्वस्मिन् परिच्छेदे यद् दृष्टं तदेव अविद्यामाया। किमर्थं तस्मिन् कामं नास्ति इति वा? इत्युक्ते कामक्रोध लोभः इति एतत् सर्वं। तर्हि अवश्यं पश्यतु, कार्यालये कार्यं करोति, तस्मिन् षड्रिपुः भवति वा न वा? आमां, कामः अस्ति इति वदति वा? कामरूपेण सः कार्यं करोति। अस्तु, न भवति किम्? आमाम्, आं वदतु। आफीस् पालिटिक्स् इत्युक्ते किम्? ओके ओके, तर्हि तेन किं वक्तुमिच्छति? किं वक्तुमिच्छामि, अविद्यामाया मार्गेण प्रथमं दुष्कर्म इति न दृश्यते। सामान्यतया न दृश्यते, सत्यं, सामान्यतया न दृश्यते, दुष्कर्म इति न दृश्यते। कर्म एव चिन्तयन्ति, किन्तु कालान्तरेण परिवर्तनं भविष्यति, तदेव दुष्कर्म भवति। किमर्थं चेत् प्रगतिम् अवरुध्यति सूक्ष्मं प्रति इति मया उक्तम्। आमां, सम्यक् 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 सम्यक्, इदानीम् अवगतं यद् भवान् वक्तुम् इच्छति। इदानीं पूर्तम्। आं, समीचीनं, सम्यक्। इतोपि किमपि वक्तव्यं वा? न, सर्वम्। अस्तु अस्तु, सम्यक्, बहु सम्यक् सम्यक्। प्रथमतया मया न बुद्धं, सम्यक्तया न अवगच्छति इति मया न बुद्धम्। इदानीम् अवगच्छामि यद् भवान् वदति, सम्यक् अस्ति, समीचीनम्, उत्तममस्ति। अस्तु, तर्हि सुचित्रा भगिनी अग्रे पठितुम् इच्छति वा भगिनि? इदानीं सम्यक्तया श्रूयते, वदतु भगिनि। अस्तु, कुतः आरम्भं करणीयं? ये विद्यामायाः अनुसरणं कुर्वन्ति। ये विद्यामायायाः अनुसरणं कुर्वन्ति तेषां 4 वर्गेषु विभागः शक्यते। प्रथमं, ये प्रकृतिनियमानाम् अनुसरणं कुर्वन्ति अपि च जीवात्मनः प्रगतेः कृते प्रयासं कुर्वन्ति, ते सज्जनाः सन्ति। द्वितीयं, ये प्रकृतिनियमानाम् अनुसरणं कुर्वन्ति परन्तु जीवात्मनः प्रगतेः कृते प्रयत्नान् कर्तुम् उदासीनाः सन्ति। तृतीयं, ये प्रकृतिनियमान् अनुसरणं न कुर्वन्ति अपि च जीवात्मनः प्रगतेः कृते प्रयत्नान् कर्तुम् उदासीनाः सन्ति, एते निम्नाः इति उच्यन्ते।
चतुर्थं ये प्रकृतिनियम अनुसरणं न कुर्वन्ति ते जीवात्मनः अवनतिहेतुः अपि भवन्ति। यथा एते अधमतमात् अधमतराः भवन्ति। अत्र ये जनाः तत्र 4 विभागः सन्ति विद्यामायाः अनुसरणे। तत्र प्रथमं ये भवन्ति ते प्रकृतेः नियमानाम् अनुसरणं कुर्वन्ति, अनन्तरं जीवात्मनः अग्रगते सृष्टिचक्रे अपि दशवादनतः द्वादशवादन अग्रगति कर्तुम् इच्छन्ति, तत्रापि ते प्रयासं कुर्वन्ति। ते जनाः सन्ति, ते सज्जनाः इति उच्यन्ते। द्वितीयस्तरे भवन्ति ये प्रकृतिनियमान् तु अनुसरणं कुर्वन्ति, नियमस्य पालनं कुर्वन्ति, परन्तु जीवात्मनः अग्रगतेः तेषाम् उदासीना वर्तते। अनन्तरं तृतीयस्तरे ये भवन्ति ते प्रकृतेः नियमानाम् अनुसरणं न कुर्वन्ति। अनन्तरं ते अग्रगतेः अपि तेषाम् इच्छा न वर्तते, तेषाम् उदासीनाः सन्ति। अतः ते तृतीयस्तराः सन्ति। तत्र प्रकृतिनियमस्य पालनमपि न भवति, जीवात्मनः अग्रगतेः प्रयासमपि न भवति। एते ये तृतीयस्तराः ते तु निम्नाः इति वक्तुं शक्यते। चतुर्थस्तरे ये भवन्ति ते तु न तु प्रकृतिनियमस्य अनुसरणं कुर्वन्ति, न तु ऊर्ध्वगतिमपि तेषाम् इच्छा नास्ति, परन्तु अधगतेः अपि तेषाम् इच्छा वर्तते। अतः ते जीवात्मनः अधगतेः कारणं भवन्ति। दशवादनतः पुनः ते अधोगतिं कृत्वा कुत्र पुनः आरम्भं कुर्वन्ति न जानीमः। एतादृशः तेषां स्थितिः वर्तते। ये चतुर्थे स्तराः सन्ति ते तु अधमतमात् अधमतराः भवन्ति, ते अधमाः सन्ति इति वक्तुं शक्यते। तदेव भगिनि। आमां, समीचीनं भगिनि, समीचीनम्। इत्युक्ते तृतीयचतुर्थस्तराः तु पशवः एव सन्ति, द्वितीयस्तरे तत्र किञ्चित् कश्चन प्रयासः अस्ति, परन्तु साधनां न करोति एतावता, प्रकृतेः नियमानां पालनं करोति। तृतीयस्तरे चतुर्थस्तरे तु तदपि न ते कुर्वन्ति। अस्तु, समीचीनं भगिनि। सहजनैतिकता इत्युक्ते तद् द्वितीयस्तरे भवति वा? किं सहजनैतिकता, the easy morality, that falls in the second category va? They are good as long as things are good. What is sahajana? I don't know what is sahajana. No, sahaja naitikata. सहजनैतिकता इत्युक्ते यमनियमानां पालनम् इति वा? The people, they are good as long as things are good. Oh, people are good as long as easy things are good. Yes. Oh, okay. They don't do harm to others as long as their interest is not harmed. द्वितीयस्तरे भवितुमर्हति। द्वितीयस्तरे भवितुमर्हति। भगिनी, प्रकृतिनियमान् इत्युक्ते आहार, व्यवहार, व्यायाम इति योगनिष्ठजीवनस्य ये अङ्गानि सन्ति, आसन, प्राणायाम, सेवा, स्वाध्याय, सेवा, लोकसेवा इति सर्वं तेन अग्रगतिः भवति, प्रकृतिः अपि अग्रगतिः भवतु इति एव इच्छति। अतः तस्य विद्यामायायाः पालनेन अग्रगतिः भवति। अतः तादृशनियमानां पालनम् आवश्यकमस्ति। अवनति हेतु इत्यस्य अर्थं किमस्ति? अन्तिमवाक्यम् अवनति डिग्रेडेशन् इत्युक्ते तत्र they degrading themselves, they degrading their mind even worse than animals. Okay. So अग्रिमजन्मनि तेषां जन्म पाषाणखण्डरूपेण भवितुमर्हति अथवा भवति।
भविष्यति तादृशं। धन्यवादः। ओके, भवतेव स्वीकरोतु अग्रे। सगुणब्रह्मण मनुष्यनिर्माणे उद्देश्यम् अस्ति यत् मनुष्यैः सूक्ष्मं प्रति स्वमार्गः अनुसर्तव्यः येन ते पुनः परमपदं प्रत्यागच्छन्ति। अयमेव मनुष्याणां स्वभावधर्मः भवति। परमपदं प्राप्तुं प्रयत्नः आवश्यकः जीवात्मनः उन्नयनार्थं। कर्माणि अपि प्रकृतिनियमानुसारं भवेयुः। एवं चेत् प्रकृतिः प्रगतिविघ्नान् न सृजति। अतः प्रथमवर्गस्य जनाः अर्थात् सज्जनाः स्वभावजाः प्राकृतमनुष्य यतो हि भावानुसारं कार्यं कुर्वन्ति यदर्थं सगुणब्रह्मणा मनुष्याः निर्मिताः तदर्थं ते सज्जना एव पूरयन्ति। सगुणब्रह्म अपि मनुष्याणां सूक्ष्मं प्रति फ्रम् 10 द्वादशवादनं प्रति प्रगति कर्तुम् इति सगुणब्रह्मणस्य अपि उद्देशः अस्ति। सर्वे तस्मिन् लीना भवन्, किन्तु यदि प्रथमं मनुष्यस्य स्वस्य पुरुषार्थ इति प्रयास आवश्यकम् अस्ति। मनुष्य यदि स्वधर्मस्य पालनं करोति, यदा प्रथमस्तरे वयं दृष्टवन्तः सज्जनाः ये सन्ति, ये स्वस्य नियमापि पालयन्ति अपि तेषां हृदि परमपुरुषप्रति प्रीतिः अस्ति। तत्र गन्तुं ते अपि साधनां कुर्वन्ति इति तत्र सगुणब्रह्म तैः तस्मै अपि अनुग्रहं करोति। तेषां इति अस्ति, तेषां यत् इच्छा अस्ति तस्य पूरणं करोति सगुणब्रह्मण। इत्युक्ते तत्र सृष्टेः नियमानुसारम् अस्माकम् अग्रगतिः भवतु इत्येव प्रकृतिः अपि इच्छति खलु। शीघ्रतया अस्माकं प्रगतिः भवतु इत्येव सगुणब्रह्मणः उद्देशः अस्ति। तदर्थम् अस्माभिः प्रयासः करणीयः। ये जनाः प्रथमस्तरे सन्ति, उत्तमजनाः, ते अवश्यं कुर्वन्ति, प्रकृतेः नियमानां पालनं कुर्वन्ति, अपि च साधनामपि कुर्वन्ति। अतः झटिति तेषाम् अग्रगतिः भवति। ये न कुर्वन्ति तेषां तु अधोगतिः भवति इति जानीमः। अस्तु भगिनि, तर्हि स्वामीजी स्वीकर्तुम् इच्छति वा? पशवः अपि प्रकृतिम् अनुसरन्ति, परन्तु चैतन्यस्य स्पष्टप्रतिबिम्बस्य अभावात् ते स्वचैतन्यस्य उन्नत्यै कमपि प्रयासं कर्तुं न शक्नुवन्ति। द्वितीयवर्गस्य जनाः ये केवलं प्रकृतिनियमान् अनुसरन्ति, ते पशुभ्यः कथञ्चिदपि भिन्नाः न भवन्ति। ते स्वेषु पूर्णतया प्रतिबिम्बितस्य अणुचैतन्यस्य उपयोगं न कुर्वन्ति। अतः तेषां विषये अन्यत् किमपि न वक्तुं शक्नुमः, यतः ते मनुष्यवेषे पशवः सन्ति। अस्तु, अत्र अणुचैतन्यस्य इत्युक्ते किम् आर्य? जीवात्मा, यूनिट् कान्शियस्नेस्। अच्छा, ओके, दट्स् द ट्रान्स्लेशन्। जीवचैतन्यम् इति जीवात्मा, जीवात्मा। पशवः किं प्रकृतिं न अनुसरन्ति? ते अवश्यम् अनुसरन्ति, किन्तु स्पष्टरीत्या
चैतन्यप्रतिबिम्बं न भवति इति कृत्वा ते मुमुक्षुत्वं न भवति तेषाम्। अतः प्रयत्नमेव न भवति। ये केवलं प्रकृतिनियमान् अनुसरन्ति, बहवः जनाः तु केवलं प्रकृतिनियमान् यदस्ति अनुसरन्ति। अतः पशुजीवनम् एव ते अवलम्बन्ति। किमर्थं चेत् मनुष्यः अपि पशुः अस्ति, किन्तु उन्नतिं प्रति तस्य भावः अपि भवेत्, तदेव भेदः अस्ति इति पूर्वं दृष्टम्। तेषां विषये अन्यं किमपि वक्तुं न शक्नुमः। अतः इत्युक्ते द्वितीयस्तरे ये जनाः सन्ति, भगिनी सुचित्रा भगिनी उक्तवती सहजनैतिकता इति। सहजनैतिकता इति एव पर्याप्तम् इति नास्ति, ते अपि पशवः एव सन्ति। यावत्पर्यन्तम् अग्रगतिः न भवति दशवादनात्, until I don't become 10.01 or 10.02, I don't make effort for that, तावत्पर्यन्तं पशवः एव सन्ति। अतः द्वितीयस्तरे अपि पशवः एव, पशवः तत्र बहिः मनुष्याः, अन्तः पशवः। तृतीयस्तरे मृगाः चरन्ति। मनुष्यरूपेण मृगाः चरन्ति, सत्यं। तृतीयचतुर्थस्तराः तु अधमतमाः एव, यतोहि ते तदपि न कुर्वन्ति। अतः द्वितीयतृतीयचतुर्थस्तराः सर्वे पशवः। पशुषु अपि स्तराः सन्ति तत्र। ओके, अस्तु। तर्हि सुचित्रा भगिनी अग्रे स्वीकरोति वा? आं भगिनि। तृतीये चतुर्थे च वर्गे ये सन्ति ते वस्तुतः पशुभ्यः अधमाः सन्ति। पशवः तु प्रकृतिनियमान् अनुसृत्य जीवात्मनः उन्नयनार्थं कमपि प्रयासं न कुर्वन्ति, यतः तेषु चैतन्यं स्पष्टतया न प्रतिबिम्बितम्। स्वेषां सर्वेषां कर्मणां कृते पूर्णतया प्रकृतिनिर्भराः सन्ति। पशवः कालान्तरेण स्पष्टतया विकसितं प्रतिबिम्बितम् अणुचैतन्यं प्राप्नुवन्ति। तृतीयचतुर्थवर्गयोः तु निम्नतराः च जनाः स्वेषु सम्पूर्णतया प्रतिबिम्बचैतन्यस्य उपयोगं न कुर्वन्ति, तथा च प्रकृतिनियमानां विरुद्धं ते कार्यं कुर्वन्ति। निम्नतमाः न केवलं प्रकृतिनियमानां विरुद्धं कार्यं कुर्वन्ति, अपि तु स्वकर्मणां माध्यमेन अणुचैतन्यस्य प्रतिबिम्बे अधिकक्षयमपि आनयन्ति। एतौ न केवलं मानवरूपेण पशु, अपि तु पशुभ्यः अपि नीचौ स्तः। अत्र ये तृतीयचतुर्थे स्तरे सन्ति तेषां स्तरः किमिति, ते पशुभ्यः अपि अधमाः सन्ति। पशवः तु प्रकृतिनियमम् अनुसृत्य तेषां यत्किमपि जीवनस्य पालनं कुर्वन्ति। ते कदाचित् नियमस्य उल्लङ्घनं न कुर्वन्ति, परन्तु ये मनुष्यरूपी पशवः सन्ति, तृतीयस्तराः वा चतुर्थस्तराः, ते तु तेषां चैतन्यस्य प्रतिबिम्बं तु भवति, परन्तु तेषां प्रति तत् चैतन्यस्य प्रतिबिम्बं वा तस्य अग्रगतिः, जीवात्मनः अग्रगतिः प्रति तेषां चिन्तनमपि नास्ति। ते सर्वदा तु ते प्रायतः प्रकृतिनियमानां विरुद्धमपि कार्यं कुर्वन्ति, अनन्तरं ते जीवात्मनः अधोगतेः अपि नयन्ति। अधोगतिं भवति, अणुचैतन्यस्य क्षयमपि आनयन्ति। अतः ते तु
यद्वयं वदामः मनुष्यरूपी पशवः एव अथवा पशुभ्यः अपि नीचतराः ते भवन्ति ये तृतीयचतुर्थे स्तराः तृतीयचतुर्थे स्तरे जनाः सन्ति प्रकृतेः नियमस्य पालनं कृत्वा पशवः किमपि किं वदामः तेषाम् इच्छा तु फैनैट् अस्ति अतः ते किमपि अणुचैतन्यस्य चिन्तनमपि न भवन्ति परन्तु ते पशुभ्यः सन्ति परन्तु तादृशः स्थितिः मानवानां नास्ति ते तेषां यद् इन्फैनैट् डिसैर् अस्ति इति परन्तु ते तस्य अनुपयोगं ते तस्य किं कुर्वन्ति दुरुपयोगं कुर्वन्ति दुरुपयोगं कृत्वा ते जीवात्मनस्य अधोगतिः आनयन्ति तदेव समीचीनं वस्तुतः ये द्वितीय तृतीय चतुर्थस्तरे ये जनाः सन्ति तेषु सामर्थ्यम् अस्ति साधनां कर्तुं तेषु सामर्थ्यम् अस्ति प्रकृतेः नियमानां पालनं कर्तुं तेषु सामर्थ्यम् अस्ति परन्तु सामर्थ्यस्य प्रयोगं न कुर्वन्ति अतः ते पशवः इति अपि वक्तुं न शक्नुमः वस्तुतः ते पशुभ्यः अपि अधमाः सन्ति यतोहि पशुषु तु तादृशसामर्थ्यं नास्ति अग्रगतिं प्राप्तुं सामर्थ्यं नास्ति अतः ते तस्य किं प्रकृतिनियमानुगुणं ते व्यवहरन्ति परन्तु मनुष्येषु सामर्थ्यं वर्तते परन्तु सामर्थ्यम् अस्ति चेदपि चैतन्यस्य प्रतिबिम्बस्य विकासाय ते प्रयत्नं न कुर्वन्ति अतः ते वस्तुतः पशुभ्यः अधमाः सन्ति इति सामर्थ्यस्य व्यर्थता अत्र वयं द्रष्टुं शक्नुमः ओके तर्हि अन्तिमपरिच्छेदः सरला भगिनी स्वीकरोतु कर्मणां प्रतिक्रिया कर्मफलानि अनुभोक्तव्याः भवन्ति इति पूर्वाध्याये दर्शितमासीत् न कश्चित् तेषाम् अनुभवात् मुक्तः भवति स्वस्य कर्मणां प्रतिक्रियाः स्वयमेव अनुभोक्तव्याः भवन्ति अनेके सन्ति ये अस्याः प्रतिक्रियायाः कर्मफलानां दुःखात् पालयनस्य अभिप्रायेण विविधा पद्धतिः प्रयतन्ते तेषां प्रयत्नाः पद्धतयः च कियत्पर्यन्तं युक्तिपूर्वकात् तर्क आधारिताः च सन्ति अपि च प्रतिक्रिया अनुभवात् कर्मफलात् पलायितुं ते सफला भवितुम् अर्हन्ति वा इति अधः चर्च्यते स्वस्वकर्मणा स्वस्वकर्मफलानि भोक्तव्यानि इति तु प्रकृतेः नियमः अस्ति यदि स्वस्य कर्मफल अस्माभिः स्वकर्म एव भोक्तव्यं भवति किन्तु यदि कर्मफल दुःखम् अस्ति तो तस्य निवारणार्थं जनाः बहवः अन्या प्रयत्नः प्रयासं कुर्वन्ति यथा ये ज्योतिषं प्रति गच्छन्ति वा के पूजां कारयन्ति इति तो तेषां दुःखस्य फल अपगच्छति वा तस्य न्यूनं भवति इति द्रष्टव्यम् अधोभागे पुनः तस्य दीर्घचर्चा अस्ति किन्तु इति अस्माभिः मन्तव्यं यत् कर्मफल कर्म अहं करोमि तस्य कर्मफलं मया एव भोक्तव्यं भवति न तु को अन्य मम कर्मफल कर्मफलं मम कर्मफल अन्य प्रति न गच्छति इति अस्ति मया एव तस्य भोक्तुं कर्तव्यम् इति अस्ति मया एव तस्य अनुभवः कर्तव्यः
तस्मात् सत्यं। वयं पलायितुं न शक्नुमः। आमां समीचीनं। हिंदी में इन हिंदी भाषा में जैसी करनी तैसी भरनी, ऐसे होते हैं। वॉट एवर यू हैव डन यू विल गेट इट अकॉर्डिंग टू। सत्यं कुर्मः तस्य फलम् अवश्यं भवति। तस्य अनुभवः अस्माभिः एव भोक्तव्यः। तद् जीवात्मा प्रत्येकस्मिन् यः जीवात्मा अस्ति सः एव तस्य अनुभवं प्राप्नोति, न तु अन्यः। परन्तु भिन्नभिन्नमार्गेण तस्य कर्मफलात् यद् दुःखं लभ्यते तस्य निवारणार्थं प्रयासं जनाः कुर्वन्ति। अस्तु, इतः अग्रे गच्छामः खलु। अत्र स्थगनं कुर्मः। तर्हि किमपि वक्तव्यं वा? अस्तु तर्हि धन्यवादः, नमस्कारः। धन्यवादः भगिनी। नमस्कारः। हरि ओम्, धन्यवादः। नमस्कारः।